त्वयि विहरणलोले बालजालैः प्रलम्ब प्रमथनसविलम्बे धेनवस्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषीकाख्यमीशां बभूवुः अनधिगतनिदाघक्रौर्यवृन्दावनान्दात् बहिरितमुपयाताः काननं धेनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रसरविसरदम्भस्याकुला स्तम्भमापुः तदनु सहसहायैर्दूर्यमन्युष्य शौरे गलितसरणिमुज्जारण्यसञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमाणे तुमारा त्वयि गतवती हि सर्वतोऽग्निर्जृम्भे सकलहरिदीप्ते घोरभाङ्कारभीमे शिहिनि विहतमार्गा अर्धदग्धा हि वार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनु दवदहनोऽसौ कुत्र मुञ्जाडवीसा सपतिव वृतिरेत्ते हन्तभाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरः पाडलादी प्रसवनिकरमात्रग्राह्यघर्मानुभावे त्वयि विमुखमिवोच्चैस्तापभारं वहन्तं तव भजनवदन्तः पङ्गमुच्छोषयन्तं तव भुजवदुदञ्जत् भूरितेजप्रवाहं तपसमयमनैशीर्यामुनेषु स्थलेषु तदनु जलदजालैस्त्वद्वपुस्तुल्यभाभिर्विकसदमलविद्युत्पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी वनैषिः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः पुत्रकारी स्फुटकुटजगदम्बस्तोमपुष्पाञ्जलिं च प्रविदधदनुभेजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्जारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्